शरज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां वरत्रासत्राण स्फटिकघुटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्ष मधुरिमधुरिणः पणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं विरिञ्चि प्रेयस्याः तरुणतर शृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वां सह जननी संचिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिः वाग्देवी वदनकमलामोद मधुरैः तनुश्चायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवं सर्वामुर्वीं अरुणिमनिमग्नां स्मरति यः भवन्त्यस्य त्रस्यद्वनहरिणशालीन नयनः सहोर्वश्य वश्यः कति कति न गीर्वाण गणिकः मुखं बिन्दुं कृत्वा कुचयुगम् अधस्तस्य तदधः हरार्धं ध्यायेत्यो हरमहिषिते मन्मथकलां ससद्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमभ्याशु भ्रमयति रवीन्दुस्तनयुगाम् किरन्तीम् अङ्गेभ्यः किरणनिकुरुम्ब अमृतरसं हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टादृष्ट्या सुखयति सुधाधर सिरया तटिल्लेकातन्वीं तापनशशिवैश्वानरमयीं निषण्णां षण्णामपि उपरि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तः ददति परमाह्लादलहरीं भवानि त्वं दासे मयि वीतरदृष्टिं सकरुणाम् इति स्तोतं वाञ्छन् कथयति भवानि त्वम् इति यः तदेव त्वं तस्मै दिशसि नित्यसयुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनिराजितपदां त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोः अपरमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलम् अरुणाभं त्रिनयनं कुचाभ्यमानं रं कुटिलशशिचूडालमकुटम् जगत्सूते दाता हरिरवति रुद्रः क्षपयते
तिरस्कुर्वन्येतत् स्वमपि वपुरीशस्तिरयति सदा पूर्व सर्वं तदिदमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचलितयोः भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहन मणिपीठस्य निकटे स्थिता ह्येते शश्वन् मुकुलितकरोत्तंस मकुटः